पश्यन्तु आचार्य चाणक्येन रचितं राजनीतिसमुच्चयम् इति ग्रन्थं वर्तते। तस्य द्वितीये श्लोके वयं स्मः। इदानीं वयं पठामः। भोज्यं भोजनशक्तिश्च रतिशक्तिर्वराङ्गना विभवो दानशक्तिश्च नाल्पस्य तपसः फलम्। भोज्यं भोजनशक्तिश्च रतिशक्तिर्वराङ्गना विभवो दानशक्तिश्च नाल्पस्य तपसः फलम्। पश्यन्तु अत्र कानि सन्ति संयुक्तानि पदानि। भोजनशक्तिः च इति भोजनशक्तिश्च, भोजनशक्तिः च, रतिशक्तिर्वराङ्गना, रतिशक्तिः वराङ्गना, विभवो दानशक्तिश्च, विभवः दानशक्तिः च, नाल्पस्य न अल्पस्य। एवं सन्ति संयुक्तानि पदानि। वयं तत्र एतस्य श्लोकस्य अन्वयं कुर्मः। भोज्यं भोजनशक्तिः, वराङ्गना रतिशक्तिः, विभवः दानशक्तिः च, एतानि अल्पस्य तपसः फलम्। एतानि न अल्पस्य तपसः फलम्। न अल्पस्य तपसः फलम्। एवं च तर्हि इदानीं वयं पश्यामः समस्तानि पदानि। भोजनशक्तिः, भोजनस्य शक्तिः, भोजनपाचनार्थं पाचनाय शक्तिः, भोजनाय शक्तिः, एवं रतिशक्तिः, रतये शक्तिः, पुनश्च दानशक्तिः, दानाय शक्तिः। एवं वयं समस्तपदं जानीमः। तदनन्तरमेव अस्मिन् श्लोके समागतानि पदानि यानि सन्ति तेषां कः परिचयः। भोज्यं पश्यन्तु। अजन्त आकारान्त नपुंसकलिङ्ग शब्दः। अत्र प्रथमा विभक्ति एकवचनं विद्यते। भोजनशक्तिश्च, अत्र अजन्त इकारान्त स्त्रीलिङ्ग शब्दः। अत्र अस्ति प्रथमा विभक्ति एकवचनं। च इति समुच्चयार्थे अस्ति। रतिशक्तिः, रतिशक्तिः इत्यत्रापि अजन्त अकारान्त इकारान्त स्त्रीलिङ्ग शब्दः। अस्मिन् पदेपि प्रथमा विभक्ति एकवचनं विद्यते। वराङ्गना अजन्त आकारान्त स्त्रीलिङ्ग शब्दः। अस्मिन् पदेपि प्रथमा विभक्ति एकवचनं विद्यते। विभवः इत्यत्र अजन्त अकारान्त पुल्लिङ्ग शब्दः। अस्मिन् पदे प्रथमा विभक्ति एकवचनं विद्यते। शान दानशक्तिश्च, अत्र अजन्त इकारान्त पुल्लिङ्ग शब्दः। अस्मिन् पदे अस्ति प्रथमा विभक्ति एकवचनं। पुनश्च नाल्पस्य, न इति अव्ययम्, अल्पस्य, अल्पस्य इति अजन्त अकारान्त नपुंसकलिङ्ग शब्दः। एतत् पदमस्ति तपसः इति पदस्य विशेषणम्। अतः अजन्त आकारान्त नपुंसकलिङ्ग शब्दः। तस्य षष्ठी विभक्तौ एकवचने भवति अल्पस्य। पुनः तपसः इति हलन्त सकारान्त नपुंसकलिङ्ग शब्दः। अस्मिन् पदे अस्ति षष्ठी विभक्ति एकवचनं। फलम् इत्यत्र अजन्त आकारान्त नपुंसकलिङ्ग शब्दः। अत्रापि प्रथमा विभक्ति एकवचनं विद्यते। इदानीं वयं ज्ञातवन्तः अत्र समागतानां पदानां कः परिचयः। इदानीं वयं समागतानां पदानां वयं व्याख्यां कुर्मः। पश्यन्तु भोज्यं भोजनं, भोज्यं भोजनं, सुस्वादु भोजनं, भोजनशक्तिः, भोजनशक्तिः, भोजनपाचनाय शक्तिः, वराङ्गना सुंदरी स्त्री, श्रेष्ठा स्त्री, रतिशक्तिः, रतिशक्तिः, रतये, रतिशक्तिः, प्रेम शक्तिः, संसर्ग शक्तिः, विभवः धनं, दानशक्तिः, दानाय शक्तिः, संप्रदान शक्तिः,
नाल्पस्य न न्यूनस्य तपसः उत्कृष्टकर्मणः फलं सिद्धि प्राप्तव्यम्। एवमस्ति अस्य श्लोकस्य शाब्दिकी व्याख्या। वयम् इदानीम् एतत् श्लोकं किं कुर्मः, सामान्यरूपेण एतस्य श्लोकस्य सरलार्थं वयं पश्यामः। अत्र आचार्यचाणक्यः निगदति यत् लोकेऽस्मिन् नाल्पस्य तपसः फलं कानि कानि सन्ति तेषां विषये इदानीं विवृणोति। भोजनं, प्रथमं तावत् भोजनं, सुस्वादु भोजनं, पुनश्च भोजन पाचनस्य कृते शक्तिः, तदनुगुणं वराङ्गना सुन्दरी स्त्री, पुनश्च तस्याः स्त्रियाः संभोगाय शक्तिः, पुनश्च विभवः धनं, तस्य धनस्य परेषां संप्रदानाय शक्तिः। एतानि सर्वाणि यत्र कुत्रापि भवन्ति तत्तु न न्यूनस्य फलम् अपि तु महत्कर्मणः फलं भवति। तत् एवमाशयः वर्तते। पश्यन्तु, क्वचित् एवमपि दृश्यते यत् सुस्वादु भोजनं तु अस्ति गृहे, परन्तु तद् भोजन पाचनाय उदरे शक्तिः नास्ति। अतः किं कुर्मः, तर्हि सुन्दरं भोजनं दृष्ट्वापि भोजनं न कुर्मः। अतः यदि सुस्वादु भोजनम् अस्ति, सुस्वादु भोजनस्य उपस्थितिः यदि भवति तदपि तपसः फलं, महत् तपसः फलं। तथापि यदि भोज्यमस्ति, सुन्दरं भोजनम् अस्माभिः लभ्यते, परन्तु तद् भोजनस्य पाचनाय अस्माकं पार्श्वे शक्तिः नास्ति, तर्हि तदपि न्यूनता एव अस्ति। अतः भोज्यं सुस्वादु भोजनेन सह तद् भोजनपाचनाय शक्तिः अपि भवेत्। एतदपि महतां कर्मणां फलमेव। पूर्वैः कृतानि यानि कर्माणि सन्ति तेषां कर्मणाम् एव फलमेव वर्तते। अतः भोजनशक्तिः। पुनश्च वराङ्गना। अस्माकं जीवने वयम् अपेक्षामहे वराङ्गनां श्रेष्ठां सुन्दरीं च, परन्तु यदि श्रेष्ठा सुन्दरी भवति, तया सह यदि अस्माभिः संसर्गः, रतिः, प्रेम, शक्तिः अस्माकं पार्श्वे न भवति, तर्हि वराङ्गना तु केवलं नाम एव वराङ्गना अस्मत्कृते भवति, न तु भोगनार्थम् अस्माभिः तस्याः प्रयोगः विधीयते। तो एतदर्थं वराङ्गना श्रेष्ठा स्त्री अपि स्यात्, तेन सह तया सह रतिशक्तिः अपि स्यात्, प्रेमशक्तिः अपि स्यात्। पुनश्च धनं। वयं धनस्य कृते बहु परिश्रमं कुर्मः, अधिकं परिश्रमं कुर्मः। यदा धनम् आगच्छति तदा एव वयं किं कुर्मः, धनस्य सञ्चयं कुर्मः। यदि वयम् ये जनाः येषां जीवने धनस्य आवश्यकता अस्ति, यदि तत्क्षणे वयं तद्धनं किं कुर्मः, वितरामः, निश्चयेन तस्य धनस्य वास्तविक प्रयोगः विद्यते। अतः विभवः दानशक्तिश्च। आशयः वर्तते धनवासस्य, धनस्थितिः एव तपसः फलं, महत् तपसः फलं वर्तते। परन्तु तथापि यदि धनमस्ति, यदि तस्य दानं न क्रियते अस्माभिः, तर्हि धनस्य नाशः एव भवति। अतः यथा धनस्य प्राप्तिः नाल्पस्य तपसः फलं वर्तते, तथा एव दानशक्तिः अपि नाल्पस्य तपसः फलं विद्यते। यदि धनम् अस्ति, यदि वयं तस्य किं कुर्मः, अस्माकं मनसि इच्छा भवति, परेषां कृते वयं तत् धनं दद्मः,
निश्चयेन तद तदेवपि नालपस्य तपसा फलं भवति। विभवस्थिति विभवोपस्थितिः किं विभवोपस्थितिः न केवलं नालपस्य तपसा फलम् अपितु विभवेन सह दानशक्तेः उपस्थितिः अपि नालपस्य फलं विद्यते। तथैव भोज्यम् अस्ति, परन्तु भोजेन सह भोजनशक्तिः अपि यदि विद्यते चेत् तदेव नालपस्य तपसा फलं विद्यते। सुन्दर स्त्री अस्ति, तया सह रतिशक्तिः अस्ति, तदपि नालपस्य तपसा फलं विद्यते। अतः पश्यन्तु, पदार्थः तेन सह भोग्यशक्तिः अपि स्यात्। यदि पदार्थः अस्ति अस्माकं पार्श्वे, यदि तस्य प्रयोगः न क्रियते अस्माभिः, निश्चयेन सः पदार्थः एकस्मिन् काले नष्टताम् एष्यति। तो तर्हि अतीव उत्तमः श्लोकः उक्तः आचार्य चाणक्येन। निश्चयेन अस्माकं जीवने यदि विशिष्टानां पदार्थानाम् उपलब्धिः भवति चेत् तर्हि तेषां प्रयोगः, तेषां सदुपयोगः न भवति चेत् तर्हि किं तैः पदार्थैः किं प्रयोजनम्? अत्र पश्यन्तु, आचार्य चाणक्यः कथयति, भोज्यं तु भवेदेव, परन्तु भोज्येन सह भोजनशक्तिः भवेत्। अस्माकं जीवने वराङ्गना भवेत्, परन्तु वराङ्गया सह रतिशक्तिः अपि भवेत्। धनं भवेत्, धनेन सह तस्य दानशक्तिः अस्माकं पार्श्वे भवेत्। तदा एव अस्माकं किं भविष्यति, अस्माकं जीवने एतत् चिह्नम्, एतत् प्रतीकं भविष्यति यत् अस्माभिः पूर्वजन्मनि विशिष्टानि कर्माणि अस्माभिः कृतानि, तेषां कर्मणाम् एव फलम् अस्माभिः इदानीं लप्स्यते। नो चेत् पश्यन्तु, बहवः तादृशाः धनिकाः सन्ति, तेषां पार्श्वे बहु धनमस्ति, परन्तु ते किं कुर्वन्ति, तस्य प्रयोगं न कुर्वन्ति, तद् धनस्य सदुपयोगं न कुर्वन्ति। अतः तद् धनस्य नाशः एव भविष्यति। अतः यदि कश्चिदपि धनिकः अस्ति, तस्य पार्श्वे धनं विद्यते, निश्चयेन तस्य प्रयोगः अस्माभिः कर्तव्यः परेषां दानाय। परन्तु तेषां दानशक्तिः न भवति, तो धनस्य सदुपयोगः न भवति। भोज्यम् अस्ति, पाचनशक्तिः नास्ति, तर्हि किमस्ति, भोजनं तु यथावत् यत्र अस्ति तत्रैव भविष्यति, अस्माकं कृते तस्य न कश्चन लाभः अस्ति। तथा एव वराङ्गना विषये अपि उक्तमस्ति। तो एवम् अस्मात् श्लोकात् एवं स्पष्टं भवति यत् पदार्थेन सह तत् उपभोगशक्तिः अपि स्यात्। तदा एव किं भवति, तदा एव अस्माकं महत्तपसः फलं तत्र प्रतीयते। भोज्यमस्ति, सुस्वादु भोजनम् उपलब्धमस्ति, तत्तु भोजनशक्तिः नास्ति, तर्हि तत्तु महत्तपसः फलं नैव भवितुं शक्नोति। एवम् आशयः आचार्य चाणक्येन अत्र स्पष्टीक्रियते। तो एक बार मैं हिंदी में इसका अर्थ बता देता हूँ। देखिए, बहुत सुंदर श्लोक है और इसमें आचार्य चाणक्य कहते हैं कि भोजन और भोजन यानी सुस्वादु, सुमधुर, दुर्लभ भोजन, उसके साथ भोजन को पचाने की शक्ति, सुंदर स्त्री एवं उसके साथ संसर्ग मर्यादा, उसके साथ प्रेम करने की शक्ति, धन और धन के साथ उसे देने की शक्ति, देने का जो भाव है, ये सभी थोड़ी तपस्या का फल नहीं है। ये थोड़ी तपस्या का फल नहीं है, अर्थात ये बहुत बड़ी तपस्या का फल होता है। किंतु यहाँ पर आचार्य चाणक्य ने भोज्य के साथ भोजन शक्ति, पदार्थ और पदार्थ का प्रयोग, पदार्थ का प्रयोग बहुत ही सुंदर प्रयोग किया है। तो केवल इतना ही नहीं समझना चाहिए, जिस श्लोक से स्पष्ट होता है कि केवल अमूल्य पदार्थों की उपस्थिति ही महान तप का फल नहीं होता है, अपितु उसके साथ
उसके साथ उसका प्रयोग करने की क्षमता भी जो है वो महान तप के फल का प्रतीक होता है। जैसे आज उदाहरण के लिए हम देख रहे हैं, किसी व्यक्ति के पास बहुत ही धन है, उसके द्वारा वह सुंदर सुंदर पदार्थ ग्रहण कर सकता है, लेकिन वो कई बीमारियों से घिरा हुआ है। तो घिरे होने के कारण उसके लिए जो भोज्य पदार्थ हैं वो वास्तव में वो ज्यादा ना तो खा सकता है, ना ही ज्यादा वो किसी चीज का सेवन कर सकता है। तो भोजन, सुस्वादु भोजन उसके लिए व्यर्थ ही है, क्योंकि उसके पास भोजन शक्ति का अभाव है। तो किसी तरह से उसे भोज्य तो प्राप्त हो गया, लेकिन भोजन शक्ति नहीं है, तो भोजन शक्ति के अभाव में भोज्य व्यर्थ होता है। सुंदर स्त्री के होने पर यदि उसके साथ प्रेम या उसे उसके साथ रति आदि यदि करने की शक्ति नहीं होती है, तो स्त्री के साथ उसका प्रयोग न होने के कारण उसका होना व्यर्थ ही। उससे क्या प्रयोजन है? इसी प्रकार दान है, दान इसी प्रकार धन है। धन यदि विद्यमान है तो ये अल्प फल, ये जो है अधिक फल का, अधिक तपस्या का फल तो हो सकता है, लेकिन यदि धन के साथ हमारे पास दूसरों के उपकार में, दूसरों के सहयोग में हम उस धन का प्रयोग नहीं कर रहे हैं, तो निसंदेह उस धन का वास्तविक में कोई प्रयोजन नहीं है। तो इस तरह पदार्थ और पदार्थ के साथ उसका सदुपयोग, उसका उपभोग ही औचित्यपूर्ण होता है। यदि उपभोग के अभाव में पदार्थ का कोई अस्तित्व नहीं है और वो केवल देखने मात्र से ही वो हमारे विष के समान है। जैसे कोई चीज हमारे पास उपस्थित हो लेकिन हम उसका प्रयोग न कर सके, तो हमारे अंदर उसके प्रति और ईर्ष्या, डाह और बहुत सारी जो है मानसिक विकृतियां उत्पन्न हो जाती है। तो इसी तरह जो है पदार्थ के साथ उसके पदार्थ के साथ उसके लिए उपभोग शक्ति होनी चाहिए, तभी उसका सदुपयोग हो सकता है। तो इसी श्लोक की इस भाव के साथ हम पुनः इस कक्षा को यहीं पर समाप्त करते हैं। पुनः कल हम आचार्य चाणक्य के आचार्य चाणक्य द्वारा रचित चाणक्य नीति ग्रंथ के कुछ अमूल्य और व्यवहार परक और जीवन का मार्गदर्शन करने वाले श्लोक के साथ हम कल पुनः उपस्थित होंगे। ओम शांति शांति शांति।